ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहरदिवन्दोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते स्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तृतीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् तृतीये पाठे तत्र आदौ तावत् टुदु इति धातुः अस्माभिः पठितः। तत्र अस्य दुनोति, दुनुतः, दुन्वन्ति इत्यादीनि रूपाणि साधितानि। तदनन्तरं हिनु हिनुमीन नाम हि गतौ वृद्धौ च इति धातुः पठितः। तत्र हिनुमीन इति सूत्रं पठितम्। उपसर्गस्थान्निमित्तात् परस्य एतयोर्नस्य स्यात् इति सूत्रस्य अर्थः दृष्टः। प्रहिणोति इति रूपं तत्र साधितम्। ततः हेरचङि इति अग्रिमं सूत्रं पठितम्। अभ्यासात् परस्य हिनोतेः हस्य कुत्वं स्यात् न तु चङि इति तत्र सूत्रस्य अर्थः दृष्टः। जिघाय, जिघ्यतुः, जिघ्युः इत्यादीनि रूपाणि साधितानि। ततः पृ प्रीतौ, स्पृ प्रीतिपालनयोः, स्मृ इत्यपि अत्र केचन पठन्ति, स्मृणोति इत्यादीनि रूपाणि भवन्ति तेषां मते। आप्लु व्याप्तौ, शक्लु शक्तौ, राधसाधसंसिद्धौ एते धातवः पठिताः। राधधातोः विषये राधो हिंसायाम् इति कश्चन विशेषः दृष्टः। नाम एत्वाभ्यासलोपार्थम् इदं सूत्रं तत्र पठितम्। एत्वाभ्यासलोपौ स्तः राध इति धातोः कल कितिलीटि थलिसेटि च इति अर्थः दृष्टः। ततः अशुव्याप्तौ सङ्घाते च इति धातुः पठितः। अत्र अश्नोतेश्च इत्यनेन लिटि नुडागमविशेषः दृष्टः। दीर्घात् अभ्यासात् अवर्णात् परस्य नुट् स्यात् इति अस्य अर्थः अस्माभिः दृष्टः। ततः ष्टिघ आस्कन्दने इति धातोः रूपाणि अस्माभिः स्तिघ्नुते इत्यादीनि साधितानि। ततः परस्मैपदिषु धातुषु नाम गणान्तं यावत् ये परस्मैपदिनः धातवः पठिष्यन्ते तेषु धातुषु तिक् इति धातुः पठितः। तिक्नोति इत्यादीनि रूपाणि पठितानि। अयं गत्यर्थकः अपि च आस्कन्दनार्थकोऽपि भवति। चकारग्रहणसामर्थ्येन पूर्वधातौ अथवा पूर्वधातोः यः अर्थः चर्चितः सः अर्थः अत्र लभ्यते चकारग्रहणसामर्थ्यात्। किञ्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अश्नुवीत इति आशीर्लिङि उदित्वाद् इडविकल्पं मत्वा आह अक्षीष्ट अशिशीष्टेति लुङिसिचः इट्पक्षे आह आशिष्टेति अनिट्पक्षे झलोझलि इति सिचोलोपं मत्वा आह आष्टेति ष्टिघधातुः शोपदेशः सेट् आगणान्तादिति स्वादिगणसमाप्तिपर्यन्तम् इत्यर्थः इति एतावान् भागः च अस्माभिः व्याख्यायाः पठितः। मित्राणि, अयं तृतीयः पाठः आसीत् तावत्
स्वादिप्रकरणस्य अधुना तावत् नियन्ते स्वादिप्रकरणस्यास्य चतुर्थः पाठः अस्माकं क्रमे तत्र भवति आरब्धः। चतुर्थे अस्मिन् पाठे आम् तदेव गत्यर्थकम् आस्कन्दनार्थकञ्च यत् धातुद्वयम् अस्माभिः पठितुम् आरब्धं वर्तते एवं खलु, तत् अधुना अग्रे पठनीयं वर्तते। नाम तत्र एकः धातुः पठितः, द्वितीयः धातुः तिग्गतौ इति धातुः यः वर्तते तदीयानि रूपाणि वक्तव्यानि सन्ति। तत्र तिग्नोति इति विशेषः अस्ति। तिग्नोति, तिग्नुतः, तिग्नुवन्ति, तिग्नोषि, तिग्नुथः, तिग्नुथ, तिग्नोमि, तिग्नुवः, तिग्नुमः। सम्यक्। लिटि तितेग, तितिगतुः, तितिगुः, तितेगिथ, तितिगथुः, तितिग, तितेग, तितिगिव, तितिगिम। समीचीनम्। लुटि तेगिता, तेगितारौ, तेगितारः, तेगितासि, तेगितास्थः, तेगितास्थ, तेगितास्मि, तेगितास्वः, तेगितास्मः। लृटि तेगिष्यति, तेगिष्यतः, तेगिष्यन्ति, तेगिष्यसि, तेगिष्यथः, तेगिष्यथ, तेगिष्यामि, तेगिष्यावः, तेगिष्यामः। लोटि तिग्नोतु, तिग्नुतात्, तिग्नुतां, तिग्नुवन्तु, तिग्नु, तिग्नुतात्, तिग्नुतं, तिग्नुत, तिग्नवानि, तिग्नवाव, तिग्नवाम। सम्यक्। लङि अतिग्नोत्, अतिग्नुताम्, अतिग्नुवन्, अतिग्नोः, अतिग्नुतम्, अतिग्नुत, अतिग्नवम्, अतिग्नुव, अतिग्नुम। समीचीनम्। विधिलिङ्गि तिग्नुयात्, तिग्नुयातां, तिग्नुयुः, तिग्नुयाः, तिग्नुयातं, तिग्नुयात, तिग्नुयां, तिग्नुयाव, तिग्नुयाम। आशीर्लिङ्गि तिग्यात्, तिग्यास्तां, तिग्यासुः, तिग्याः, तिग्यास्तं, तिग्यास्त, तिग्यासं, तिग्यास्व, तिग्यास्म। लुङि अतेगीत्, अतेगिष्टाम्, अतेगिषुः, अतेगीः, अतेगिष्टम्, अतेगिष्ट, अतेगिषम्, अतेगिष्व, अतेगिष्म। लृङि अतेगिष्यत्, अतेगिष्यताम्, अतेगिष्यन्, अतेगिष्यः, अतेगिष्यतम्, अतेगिष्यत, अतेगिष्यम्, अतेगिष्याव, अतेगिष्याम इति इमानि रूपाणि तत्र भवन्ति। अग्रे कः धातुः वर्तते तद्धातुविषये पश्यामः। तिक्नोति, तिग्नोति इति रूपद्वयं मूले यदुक्तं तदस्माभिः उक्तमेव। तत्र षघ हिंसायां लेखनदोषः ईषत् जातः वर्तते मम पुस्तके। हिंसायम् इति जातमस्ति, तत्र अकारः योजनीयः। अस्तु। तगहिंसायां षघहिंसायां नाम शोपदेशः अयं धातुः इति कृत्वा धात्वादेशः सः इत्यनेन षकारस्य सकारः भवति। सघ्नोति इत्यादीनि रूपाणि अत्र साधितानि भवन्ति। सघ्नोति, सघ्नुतः, सघ्नुवन्ति, सघ्नोषि, सघ्नुतः, सघ्नुथ, सघ्नवानि, सघ्नवाव, सघ्नवाम। लिटि एत्वाभ्यासलोपोऽपि स्मर्तव्यौ। ससाघ, सेघतुः, सेघुः, सेघिथ, सेघथुः, सेघ, ससाघ, ससघ, सेघिव, सेघिम। लुटि सघिता, सघितारौ, सघितारः, सघितासि, सघितास्तः, सघितास्थः, सघितास्थ, सघितास्मि, सघितास्वः, सघितास्मः। लृटि सघिष्यति, सघिष्यतः, सघिष्यन्ति, सघिष्यसि, सघिष्यथः, सघिष्यथ, सघिष्यामि, सघिष्यावः, सघिष्यामः। लोटि सघ्नोतु, सघ्नुतात्, सघ्नुतां, सघ्नुवन्तु, सघ्नु, सघ्नुहि, सघ्नुतात्, सघ्नुतं, सघ्नुत, सघ्नवानि, सघ्नवाव, सघ्नवाम। सम्यक्। लङि असघ्नोत, असघ्नुताम्, असघ्नुवन्, असघ्नोः, असघ्नुतम्, असघ्नुता, असघ्नवन्, असघ्नवम्, असघ्नुव, असघ्नुम।
विधिलिङ्गि सघ्नुयात् सघ्नुयातां सघ्नुयुः सघ्नुयाः सघ्नुयातं सघ्नुयात सघ्नुयां सघ्नुयाव सघ्नुयाम। आशीर्लिङ्गि सघ्यात् सघ्यास्तां सघ्यासुः सघ्याः सघ्यास्तं सघ्यास्त सघ्यासं सघ्यास्व सघ्यासं सघ्यास्म। लुङि तत्र आम् लुङि रूपं तदेव अत एकः मध्यनादेशः नैव किम् अतो हलादेर्लघु इति स्मर्तव्यं। सम्यक्। अतः अघासीत् अघसीत् अघासिष्णाम् अघसिष्णाम् अघासिषुः अघसिषुः अघासीः अघसीः अघासिष्टम् अघसिष्टम् अघासिष्ट अघसिष्ट अघासिषम् अघसिष्यम् अघासिष्व अघसिष्व अघासिष्म अघसिष्म इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः अग्रे आम् लृङ्लकारः अपि भवति खलु। असघिष्यत् असघिष्यताम् असघिष्यन् असघिष्यः असघिष्यतम् असघिष्यत असघिष्यम् असघिष्याव असघिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः भवति निधृषा। आदितश्च ञितः इत्यादि निमित्तं ञीत्करणम् आदित्करणञ्च। अस्तु। प्रागल्भे अयं प्रागल्भ्यार्थे भवति इति अस्ति। नाम तदेव अहं प्रगल्भोऽस्मि अथवा धार्ष्ट्यविशेषः धार्ष्ट्ययुक्तः गर्वविशेषः तादृशः विषयः अत्र प्रागल्भ्यशब्देन विवक्षितः वर्तते। अस्तु। आम् तर्हि धृष्णोति दधर्षिता इति कानिचन रूपाणि मूले दत्तानि दृश्यन्ते। वयं क्रमशः वदामः। लटि धृष्णोति धृष्णुतः धृष्णुतः धृष्णुवन्ति धृष्णोषि धृष्णुथः धृष्णुथ धृष्णोमि धृष्णुवः धृष्णुमः। लिटि दधर्ष दधृषतुः दधृषुः दधर्षिथ दधृषथुः दधृषा दधर्ष दधृषिव दधृषिम। लुटि धर्षिता धर्षितारौ धर्षितारः धर्षितासि धर्षितास्थः धर्षितास्थ धर्षितास्मि धर्षितास्वः धर्षितास्मः। लृटि धर्षिष्यति धर्षिष्यतः धर्षिष्यन्ति धर्षिष्यसि धर्षिष्यत्थः धर्षिष्यथ धर्षिष्यामि धर्षिष्यावः धर्षिष्यामः। लोटि धृष्णुतात् धृष्णोतु धृष्णोतु धृष्णुतात् धृष्णुतां धृष्णुवन्तु धृष्णुहि धृष्णुतात् धृष्णुतं धृष्णुता धृष्णवानि धृष्णवाव धृष्णवाम। णत्वं सर्वत्र द्रष्टव्यम्। लङि अधृष्णोत् अधृष्णुताम् अधृष्णुवन् अधृष्णोः अधृष्णुतम् अधृष्णुता अधृष्णवम् अधृष्णुव अधृष्णुम। विधिलिङि धृष्णुयात् धृष्णुयातां धृष्णुयुः धृष्णुयाः धृष्णुयातं धृष्णुयात धृष्णुयां धृष्णुयाव धृष्णुयाम। आशीर्लिङि धृष्यात् धृष्यास्तां धृष्यासुः धृष्याः धृष्यास्तं धृष्यास्त धृष्यासं धृष्यास्व धृष्यास्म। लुङि अधर्षीत अधर्षिष्टाम् अधर्षिषुः अधर्षीः अधर्षिष्टम् अधर्षिष्टा अधर्षिषम् अधर्षिष्व अधर्षिष्म। लृङि अधर्षिष्यत् अधर्षिष्यताम् अधर्षिष्यन् अधर्षिष्यः अधर्षिष्यतम् अधर्षिष्यत अधर्षिष्यम् अधर्षिष्याव अधर्षिष्याम इति इमानि रूपाणि एतद्धातोः भवन्ति। अग्रे धातुः वर्तते दम्भुदम्भने। वञ्चनाविशेषः दम्भनं। सम्यक्। तदेव कथयति दम्भनं दम्भः दध्नोति ददम्भ इति लटः लिटः च एकमेकं रूपं मूले उक्तं वर्तते। आदौ लटः रूपाणि वदामः।
सकर्मकः च अयं धातुः। दभ्नोति दभ्नुतः दभ्नुवन्ति, दभ्नोषि दभ्नुथः दभ्नुथ, दभ्नोमि दभ्नुवः दभ्नुमः। लिटि ददम्भ इति रेकं रूपं प्रदत्तं वर्तते, ततः अत्र कश्चन विशेषः उच्यमानः वर्तते। मूले कथयति सन्धिग्रन्थिदम्भिसुञ्जीनान् लिटः कित्वं वा इति व्याकरणान्तरम् इहाप्याश्रीयते इत्युक्तम्। एवं खलु पूर्वं तत्र क्व उक्तम् इति चेत् स्मारयति, व्याख्याता स्मारयति। भ्वादौ इति भावः, भ्वादिगणे उक्तमिदं किं सन्धिग्रन्थिदम्भिसुञ्जीनां लिटः कित्वं वा नाम विकल्पेन कित्वं वक्तव्यं, तत्र दम्भित्यपि अस्ति। एवं खलु कथयति अनिदिताम् इति नलोप इति मूले इति नलोपः। अग्रे कथयति नाम दम्भ दन्भ इति नकारः यः भवति मूलतः तस्य नलोपो भवति। कथयति ननु अनिदिताम् इति नलोपे सति अत एकल्मतेनादेशादेर्लिटि इति एत्वसिद्धेः दम्भेश्च इति व्यर्थम्। एवं खलु इत्यतः आह तस्य आभीयात् इति। एवं खलु तदिदं दम्भेश्च इति किम् इति चेत् अग्रवार्तिकं पठिष्यते। दम्भेश्च एत्वाभ्यासलोपौ वक्तव्यौ। अस्तु, परन्तु तत्र पूर्वपक्षः व्याख्यात्रा यः उपस्थाप्यमानः अस्ति सः अवलोकनीयः। किं कथयति ननु अनिदिताम् इति न लोपे सति अदेकन्वदेनादेशादिरीडित्येव सिद्धेः दम्भेश्च इति व्यर्थमित्यतः आह तस्य आभीयत्वादिति मूले द्रष्टव्यं। तस्य कस्य नलोपस्य इत्यर्थः व्याख्याता कथयति अनिदितामित्यनेन यः नलोपः विहितः तस्य आभीयत्वात् असिद्धत्वेन एत्वाभ्यासलोपयोः अप्राप्तौ यतोहि असंयुक्तः मध्यस्थः न लभ्यते खलु अकारः, अतः अप्राप्तौ वार्तिकमारभ्यते। किं दम्भेश्च एत्वाभ्यासलोपौ वक्तव्यौ। दम्भेश्च नाम दम्भ इति धातोः अपि एत्वाभ्यासलोपौ वक्तव्यौ। सम्यक्। अतः द्विवचने बहुवचने च देभतुः ददम्भतुः। एवं खलु यस्मिन् पक्षे कित्वं तस्मिन् पक्षे देभतुः नाम एत्वाभ्यासलोपौ भविष्यतः, यतोहि एत्वाभ्यासलोपाभ्यां कित्वं निमित्तं वर्तते। भ्वादौ उक्तव्यवस्थारीत्या यस्मिन् पक्षे न भवति तस्मिन् पक्षे ददम्भतुः इति रूपं भवति इति भावः। सम्यक्। कथयति इदं कित्वं पिदपिद्विषयकमिति सुधाकरादयः पिति अपि भवति अपिति सति अपि भवति। तन्मते तिप् सिप् मिप्सु देभदेभितः देभदेभिथदेभा इति रूपान्तरं बोध्यम्। अपितुविषयकमिति न्यासकारादिमते तु ददम्भ ददम्भित ददम्भ इत्येव इति नास्ति विशेषः भवतु। तर्हि कथं रूपाणि ददम्भ ददम्भतुः ददम्भ देभतुः ददम्भ देभतुः ददम्भतुः देभुः ददम्भुः इति प्रथमपुरुषे। मध्यमपुरुषे ददम्भ देभथुः ददम्भथुः ददम्भ देभ। उत्तमपुरुषे ददम्भ देभिव ददम्भिव देभिम ददम्भिम इति इमानि रूपाणि भवन्ति लिट्लकारे। सम्यक्। अस्तु, अग्रदभ्यात् इति प्रायः आशीलिनः उच्यमानं वर्तते। वयम् अन्यानि रूपाणि अपि अत्र कथयामः। लुटि दम्भिता दम्भितारौ दम्भितारः दम्भितासि दम्भितास्थः दम्भितास्थः दम्भितास्मि दम्भितास्वः दम्भितास्मः। लृटि दम्भिष्यति दम्भिष्यतः दम्भिष्यन्ति दम्भिष्यसि दम्भिष्यथः दम्भिष्यथ दम्भिष्यामि दम्भिष्यावः दम्भिष्यामः। लोटि दभ्नोतु दभ्नुतात् दभ्नुतां दभ्नुवन्तु दभ्नुहि दभ्नुतात् दभ्नुतं दभ्नुत दभ्नवानि दभ्नवाव दभ्नवाम। लङि अदभ्नोत् अदभ्नुताम् अदभ्नुवन् अदभ्नोः अदभ्नुतम् अदभ्नुत अदभ्नवम् अदभ्नवम् अदभ्नुव अदभ्नुम। विधिलिङि दभ्नुयात् दभ्नुयातां दभ्नुयुः दभ्नुयाः दभ्नुयातं दभ्नुयाता दभ्नुयां दभ्नुयाव दभ्नुयाम। आशीर्लिङि दभ्यात् दभ्यास्तां दभ्यासुः दभ्याः दभ्यास्तं दभ्यास्ता
दभ्यासं दभ्यास्व दभ्यास्म लुङि अदम्भीत अदम्भिष्टाम् अदम्भिषुः अदम्भीः अदम्भिष्टम् अदम्भिष्टा अदम्भिषम् अदम्भिष्व अदम्भिष्म लृङि अदम्भिष्यत् अदम्भिष्यताम् अदम्भिष्यन् अदम्भिष्यः अदम्भिष्यतम् अदम्भिष्यत अदम्भिष्यम् अदम्भिष्याव अदम्भिष्याम इति इमानि रूपाणि एतद्धातोः भवन्ति। दभ्यात् इति तत्र व्याख्याता कृते आशिलिङ्गे अनुजितामिति न लोपः भवतु। अस्तु, इदानीम् अग्रे धातुः वर्तते ऋधुवृद्धौ इति। एवं खलु, तत्र पाठः नष्टः अस्ति मम अग्रे न किं कथयति प्रीणने इति स्यात् प्रायः। त्रिपप्रीणने इत्येके अत्र केचन आचार्याः त्रिप इति धातुमपि पठन्ति। भवतु नाम आदौ ऋधुवृद्धौ इति एतस्य धातोः रूपाणि कथयामः। तत्र लटि दृभ्नोति नैव ऋध्नोति इति धकारव्यवधानकारणात् रणत्वं न भविष्यति। ऋध्नोति ऋध्नुतः ऋध्नुवन्ति ऋध्नोषि ऋध्नुतः ऋध्नुतः ऋध्नोमि ऋध्नुवः ऋध्नुमः लिटि तदेव तस्मान् नुडिद्विहल इत्यादिकं सवरं समर्थव्यम्। आनर्थ आनृधतुः आनृधुः आनर्थिथ आनृधथुः आनृध आनर्थ आनृधिव आनृधिम लुटि अर्थिता अर्थितारौ अर्थितारः अर्थितासि अर्थितास्थः अर्थितास्था अर्थितास्मि अर्थितास्वः अर्थितास्मः लुटि नैव लृटि अर्धिष्यति अर्धिष्यतः अर्धिष्यन्ति अर्धिष्यसि अर्धिष्यथः अर्धिष्यथ अर्धिष्यामि अर्धिष्यावः अर्धिष्यामः लोटि ऋध्नुता ऋध्नोतु ऋध्नुतात् ऋध्नुतां ऋध्नुवन्तु ऋध्नुहि ऋध्नुतात् ऋध्नुतं ऋध्नुता ऋध्नवानि ऋध्नवाव ऋध्नवाम लङि आर्ध्नोत्। एवं खलु, आडागमः अपि स्मर्तव्यः, तस्य वृद्धिः भविष्यति आटश्च इति। आर्ध्नोत् आर्ध्नुताम् आर्ध्नुवन् आर्ध्नोः आर्ध्नुतम् आर्ध्नुता आर्ध्नवम् आर्ध्नुव आर्ध्नुम विधिङि ऋध्नुयात् ऋध्नुयातां ऋध्नुयुः ऋध्नुयाः ऋध्नुयातं ऋध्नुयात ऋध्नुयां ऋध्नुयाव ऋध्नुयाम आशिलिङि ऋध्यात् ऋध्यास्तां ऋध्यासुः ऋध्याः ऋध्यास्तं ऋध्यास्ता ऋध्यासं ऋध्यास्व ऋध्यास्म लुङि आर्धीत आर्धिष्णाम् आर्धिषुः आर्धीः आर्धिष्टम् आर्धिष्टा आर्धिषम् आर्धिष्व आर्धिष्म लृङि आर्धिष्यत् आर्धिष्यताम् आर्धिष्यन् आर्धिष्यः आर्धिष्यतम् आर्धिष्यत आर्धिष्यम् आर्धिष्याव आर्धिष्याम इति इमानि रूपाणि एतद्धातुसम्बद्धानि भवन्ति। त्रिपप्रीणने भवतामपि पाठः यदि भ्रष्टः अस्ति तर्हि सः योजनीयः। त्रिपप्रीणने इत्येके मूले कथयति क्षुभ्नादित्वात् णत्वन्न क्षुभ्नादित्वान् नत्वन्न तृप्नोति इति छन्दसि गणसूत्रमस्ति। अस्तु, तत्पश्चात् आदौ वयम् अस्य धातोः रूपाणि वदामः। तृप्नोति तृप्नुतः तृप्नुवन्ति तृप्नोषि तृप्नुथः तृप्नुथ तृप्नोमि तृप्नुवः तृप्नुमः लिटि ततर्प तत्तृपतुः तत्तृपुः ततर्पिथ तत्तृपथुः ततृप ततर्प तत्तृपिव तत्तृपिम लुटि तर्पिता तर्पितारौ तर्पितारः तर्पितासि तर्पितास्थः तर्पितास्था तर्पितास्मि तर्पितास्वः तर्पितास्मः लृटि तर्पिष्यति तर्पिष्यतः तर्पिष्यन्ति तर्पिष्यसि तर्पिष्यथः तर्पिष्यथ तर्पिष्यामि तर्पिष्यावः तर्पिष्यामः लोटि तृप्नोतु तृप्नुतात् तृप्नुतां तृप्नुवन्तु तृप्नुहि तृप्नुहि तृप्नुतात् तृप्नुतं तृप्नुता तृप्नवानि तृप्नवाव तृप्नुवाम लङि अतृप्नोत् अतृप्नुताम् अतृप्नुवन् अतृप्नोः अतृप्नुतम् अतृप्नुता अतृप्नवम् अतृप्नुव
अतृप्नुम विधिलिङ्गि तृप्नुयात् तृप्नुयातां तृप्नुयुः तृप्नुयाः तृप्नुयातं तृप्नुयाता तृप्नुयं तृप्नुयाव तृप्नुयां तृप्नुयाव तृप्नुयाम आशीर्लिङ्गि तृप्या तृप्यास्तां तृप्यासुः तृप्याः तृप्यास्तं तृप्यास्ता तृप्यासं तृप्यास्व तृप्यास्म लुङि आम् तत्र अतर्पीत अतर्पिष्टाम् अतर्पिषुः अतर्पीः अतर्पिष्टम् अतर्पिष्टा अतर्पिषम् अतर्पिष्व अतर्पिष्म लृङि अतर्पिष्यत् अतर्पिष्यताम् अतर्पिष्यन् अतर्पिष्यः अतर्पिष्यतम् अतर्पिष्यत अतर्पिष्यम् अतर्पिष्याव अतर्पिष्याम इति इमानि रूपाणि भवन्ति सम्यक् अग्रे कथयति छन्दसि गणसूत्रं व्याख्याता कथयति गणसूत्रमिदं नाम स्वादिगणसूत्रम् इदं वर्तते तद्व्याचष्टे आगणान्तादिति मूले उक्तम् आगणान्तादधिकारोऽयं नाम इतः अग्रे पठ्यमानाः सन्ति ये धातवः ते धातवः छन्दसि नाम वेदे प्रयुज्यन्ते इति भावः रि क्षि चीरि जीरि दाश दृ इति षड् धातवः नैव तद् मूले अग्रे आगमिष्यति आदौ अह इति धातुः वर्तते तस्य रूपाणि पश्यामः व्याप्त्यर्थकः अयं धातुः भवति तस्य एकं क्रियापदं मूले प्रदत्तं वर्तते अह्नोति अन्यानि वयं वदामः अह्नोति अह्नुतः अह्नुवन्ति अह्नोषि अह्नुथः अह्नुथा अह्नोमि अह्नुवः अह्नुमः ततः अग्रे लिट् भवति आह आहतुः आहुः आहिथ आहतुः आह आह आहिव आहिम लुटि अहिता अहितारौ अहितारः अहितासि अहितास्थः अहितास्था अहितास्मि अहितास्वः अहितास्मः लृटि अहिष्यति अहिष्यतः अहिष्यन्ति अहिष्यसि अहिष्यत्थः अहिष्यथ अहिष्यामि अहिष्यावः अहिष्यामः लोटि अह्नोतु अह्नुतात् अह्नुताम् अह्नुवन्तु अह्नोहि अह्नुतात् अह्नुतम् अह्नुत अह्नवानि अह्नवाव अह्नवाम लङि आह्नोत् आहनुताम् आहनुवन् तदेव आडजादिनम् आटश्च आह्नोः आहनुतम् आहनुता आह्नवम् आहनुव आहनुम विधिलिङि अह्नुयात् अह्नुयाताम् अह्नुयुः अह्नुयाः अह्नुयातम् अह्नुयाता अह्नुयाम् अह्नुयाव अह्नुयाम आशीर्लिङि अह्यात् अह्यास्ताम् अह्यासुः अह्याः अह्यास्तम् अह्यास्ता अह्यासम् अह्यास्व अह्यास्म लुङि आहीत् आहिष्णाम् आहिषुः आहीः आहिष्टम् आहिष्टा आहिषम् आहिष्व आहिष्म लृङि आहिष्यत् आहिष्यताम् आहिष्यन् आहिष्यः आहिष्यतम् आहिष्यता आहिष्यम् आहिष्याव आहिष्याम इति इमानि रूपाणि अत्र भवन्ति दधा घातने पालने च इति अग्रिमः धातुः दध्नोति इत्यादि रूपाणि भवन्ति तत्र लटि दध्नोति दध्नुतः दध्नुवन्ति दध्नोषि दध्नुथः दध्नुथा दध्नोमि दध्नुवः दध्नुमः लिटि दधा ददाघ देधतुः देघुः अतएकलमध्यनादेशादिरिति यत्वाभ्यासरूपौ स्मर्तव्यौ देघिथ देघथुः देघ ददाघ ददघ णलोत्तमो वा देघिव देघिम लुटि दघिता दघितारौ दघितारः दघितासि दघितास्थः दघितास्था दघितास्मि दघितास्वः दघितास्मः लृटि दघिष्यति दघिष्यतः दघिष्यन्ति दघिष्यसि दघिष्यथः दघिष्यथ दघिष्यामि दघिष्यावः दघिष्यामः लोटि दघ्नोतु दघ्नुतात् दघ्नुतां दघ्नुवन्तु दघ्नुहि दघ्नुतात् दघ्नुतं दघ्नुत दघ्नवानि दघ्नवाव दघ्नवाम लङि अदघ्नोत् अदघ्नुताम् अदघ्नुवन् अदघ्नोः अदघ्नुतम् अदघ्नुत अदघ्नवम् अदघ्नुव अदघ्नुम विधिलिङि दघ्नुयात् दघ्नुयातां दघ्नुयुः दघ्नुयाः दघ्नुयातं दघ्नुयाता दघ्नुयां दघ्नुयाव दघ्नुयाम आशीर्लिङि
दध्यात् दघ्यात् दघ्यास्तां दघ्यासुः दघ्याः दघ्यास्तं दघ्यास्ता दघ्यासं दघ्यास्व दघ्यास्म लुङि अत एकलमदेनादेशादेर् लिट् इति स्मर्तव्यम् अदाघीत अदघीत अदाघिष्टाम् अदघिष्टाम् अदाघिषुः अदघिषुः अदाघीः अदघीः अदाघिष्टम् अदाघिष्टा अदाघिष्टम् अदघिष्टम् अदाघिष्टा अदघिष्टा अदाघिषम् अदघिषम् अदाघिष्व अदघिष्व अदाघिष्म अदघिष्म इति इमानि रूपाणि भवन्ति लङि नैव लृङि अदघिष्यत् अदघिष्यताम् अदघिष्यन् अदघिष्यः अदघिष्यतम् अदघिष्यत अदघिष्यम् अदघिष्याव अदघिष्याम इति इमानि रूपाणि भवन्ति सम्यक् कोऽयम् अग्रिमः धातुः इति पश्यामः चमुसहने इति अस्ति चम्नोति इति मूले एकं रूपं दत्तमस्ति चम्नोति चम्नुतः चम्नुवन्ति चम्नोषि चम्नुथः चम्नुथः चम्नोमि चम्नुवः चम्नुमः लिटि चचाम चेमतुः चेमुः चेमिथ चेमतुः चेम चचाम चचम चेमिव चेमिम चेमिव चेमिव क्षन्तव्यः चेमिव चेमिम लुटि चमिता चमितारौ चमितारः चमितासि चमितास्थः चमितास्थः चमितास्मि चमितास्वः चमितास्मः लृटि चमिष्यति चमिष्यतः चमिष्यन्ति चमिष्यसि चमिष्यथः चमिष्यथः चमिष्यामि चमिष्यावः चमिष्यामः लोटि चम्नोतु चम्नुतात् चम्नुतां चम्नुवन्तु चम्नुहि चम्नुतात् चम्नुतं चम्नुता चम्नवानि चम्नवाव चम्नवाम लुङि अचम्नोत् अचम्नुताम् अचम्नुवन् अचम्नोः अचम्नुतम् अचम्नुता अचम्नवम् अचम्नुव अचम्नुम विधिलिङि चम्नुयात् चम्नुयातां चम्नुयुः चम्नुयाः चम्नुयातं चम्नुयात चम्नुयां चम्नुयाव चम्नुयाम आशीर्लिङि चम्यात् चम्यास्तां चम्यासुः चम्याः चम्यास्तं चम्यास्ता चम्यासं चम्यास्व चम्यास्म लुङि अचमीत् अचा अत्र चमु इति अस्ति खलु अत्रापि अतो हलादेर्लघोः इति भवेत् खलु अतः अचामीत् अचमीत् अचामिष्टाम् अचमिष्टाम् अचामिषुः अचमिषुः अचामीः अचमीः अचामिष्टम् अचमिष्टम् अचामिष्ट अचमिष्ट अचामिषम् अचमिषम् अचामिष्व अचमिष्व अचामिष्म अचमिष्म लृङि अचमिष्यत् अचमिष्यताम् अचमिष्यन् अचमिष्यः अचमिष्यतम् अचमिष्यत अचमिष्यम् अचमिष्याव अचमिष्याम रीक्षि चिरिजिरि दाश अत्र व्याख्याता अपि कथयति दाशदृ व्याख्याता कथयति रीक्षि चिरिजिरि दाशदृ इति षड्धातवः आद्य द्वितीयौ एकाक्षरौ तदाह ऋणोति क्षिणोति अस्तु ऋणोति क्षिणोति ऋणोति इति कस्य धातोः रूपं वर्तते रि इति धातोः अतः तस्य रूपाणि कथयामः ऋणोति ऋणुतः ऋण्वन्ति ऋणोषि ऋणुतः ऋणुतः ऋणोमि ऋणुवः ऋण्वः ऋणुमः ऋण्मः अत्र लोपश्चास्य अन्यत्र स्यामोः इत्यस्य प्रवृत्तिः भविष्यति यतो हि संयोगपूर्वकत्वं नास्ति लिटि रिराय रिर्यतुः रिर्युः रिरे रिरयिथ रिरेथ रिर्यथुः रिर्य रिराय रिरय रिर्यव रिरिम एवं खलु लुटि रेता रेतारौ रेतारः रेतासि रेतास्थः रेतास्थ रेतास्मि रेतास्वः रेतास्मः लृटि रेष्यति रेष्यतः रेष्यन्ति रेष्यसि रेष्यथः रेष्यथः रेष्यामि रेष्यावः रेष्यामः लोटि ऋणोतु ऋणुताद् ऋणुतं ऋणुतां ऋण्वन्तु ऋणु ऋणुताद् ऋणुतं ऋणुत ऋणवानि ऋणवाव ऋणवाम लङि अऋणोत् अऋणुताम् अऋण्वन् अऋणोः हिंसार्थकः खलु अयं धातुः अस्तु अऋणोः अऋणुतम् अऋणुत अऋणवम् अऋणुव अऋण्व अऋणुम अऋण्व विधिलिङि ऋणुयात् ऋणुयातां ऋणुयुः ऋणुयाः ऋणुयातं ऋणुयात ऋणुयाम ऋणुयाव ऋणुयाम सम्यक् आशीर्लिङि रियात् रियास्तां रियासुः रियाः रियास्तं रियास्त रियासं रियास्व रियास्म
सम्यक्। ततः लुङि अरैषीत् अरैष्णाम् अरैषुः अरैषिः अरैष्टम् अरैष्टा अरैषम् अरैष्व अरैष्म। ततः लृङि अरेष्यत् अरेष्यताम् अरेष्यन् अरेष्यः अरेष्यतम् अरेष्यत अरेष्यम् अरेष्याव अरेष्याम इति इमानि रूपाणि भवन्ति। ततः अग्रे क्षि इत्यस्य रूपं कथयति व्याख्याता। क्षिणोति कथयति अयं भाषायामपि विद्येके। कः अयं नाम कः? क्षिधातुरित्यर्थः। तत्र प्रयोगं दर्शयति न तद्यश इति वृदिति मूले न तद्यशः शस्त्रभृतां क्षिणोति एवं खलु। अतः नाम क्वचित् काव्यस्य प्रयोगः एवं दर्शितः स्यात्। भवतु। अस्तु, तत्र अस्य रूपाणि वदामः। क्षिणोति क्षिणुतः क्षिण्वन्ति, क्षिणोषि क्षिणुतः क्षिणुतः, क्षिणोमि क्षिणुवः क्षिण्वः क्षिणुमः क्षिण्मः। लिटि चिक्षाय चिक्षीयतुः चिक्षियुः, चिक्षयिथ चिक्षेथ चिक्ष्यथुः चिक्षिय, चिक्षाय चिक्षय चिक्षीव चिक्षीम। लुटि क्षेता क्षेतारौ क्षेतारः क्षेतासि क्षेतास्थः क्षेतास्थः क्षेतास्मि क्षेतास्वः क्षेतास्मः। लृटि क्षेष्यति क्षेष्यतः क्षेष्यन्ति क्षेष्यसि क्षेष्यथः क्षेष्यथ क्षेष्यामि क्षेष्यावः क्षेष्यामः। लोटि क्षिणोतु क्षिणुतात् क्षिणुतां क्षिण्वन्तु क्षिणु क्षिणुतात् क्षिणुतं क्षिणुत क्षिणवानि क्षिणवाव क्षिणवाम। ततः लङि अक्षिणोत् अक्षिणुताम् अक्षिण्वन् अक्षिणोः अक्षिणुतम् अक्षिणुत अक्षिणवम् अक्षिणुव अक्षिण्व अक्षिणुम अक्षिण्म। विधिलिङि क्षिणुयात् क्षिणुयातां क्षिणुयुः क्षिणुयाः क्षिणुयातं क्षिणुयात क्षिणुयां क्षिणुयाव क्षिणुयाम। आश्लिङि क्षीयात् क्षीयास्तां क्षीयासुः क्षीयाः क्षीयास्तं क्षीयास्त क्षीयासं क्षीयास्व क्षीयास्म। लुङि अक्षैषीत् अक्षैष्णाम् अक्षैषुः अक्षैषीः अक्षैष्टम् अक्षैष्टा अक्षैषम् अक्षैष्व अक्षैष्म। लृङि अक्षैष्यत् अक्षेष्यत् अक्षेष्यताम् अक्षेष्यन् अक्षेष्यः अक्षेष्यतम् अक्षेष्यत अक्षेष्यम् अक्षेष्याव अक्षेष्याम इति इमानि रूपाणि भवन्ति। अग्रे कथयति तत्र ऋक्षीत्येके एजादौ इत्यन्ये। ऋक्षिणोति चीरिणोति चीरितोति चीरि इत्यस्य धातुः वर्तते। नाम अत्र प्रकृते केचन एतं धातुं ऋक्षि इत्येवं रूपेण नाम मिलित्वा अपि पठन्ति ऋक्षि इति। एवं रूपेणापि केचन पठन्ति। तेषां मते चेत् तर्हि तु प्रकृते ऋक्षणोति इति स्यात्। वा ऋक्षिणोति क्षिणोति इति ऋक्षिणोति इति इत्यादीनि रूपाणि स्युः तेषां मते। पृथक्कृत्यापि केचन जनाः अत्र एतं धातुं पठन्ति। तत्र किमपि नास्ति। रि इति पुरतः आगमिष्यति, अन्यानि रूपाणि क्षि इति यथा तद्वदेव उक्तवान् खलु ऋक्षिणोति इति। तर्हि कथं लटि कथं रूपाणि? ऋक्षिणोति ऋक्षिणुतः ऋक्षिण्वन्ति ऋक्षिणोषि ऋक्षिणुतः ऋक्षिणुतः ऋक्षिणोमि ऋक्षिणुवः ऋक्षिण्वः ऋक्षिणुमः ऋक्षिण्मः। लिटि तत्र ऋक्षि इति अस्ति खलु। ऋक्षि ऋक्षि अ ऋक्षि अ
एवं खलु रिरिक्षै अ एवं किल रिरिक्षय आयादेशः रिरिक्षै रिरिक्षाय रिरिक्षाय रिरिक्षयतुः रिरिक्षयुः रिरिक्षयुः रिरिक्षेथ रिरिक्षयेथ रिरिक्षयथु रिरिक्षयथ रिरिक्षय रिरिक्षाय रिरिक्षय रिरिक्षयिव रिरिक्षीम लिटि रिक्षेता रिक्षेतारौ रिक्षेतारः रिक्षेतासि रिक्षेतास्थ रिक्षेतास्थ रिक्षेतास्मि रिक्षेतास्व रिक्षेतास्मः लृटि लुटि उक्तानि लृटि रिक्षेष्यति रिक्षेषतः रिक्षेष्यन्ति रिक्षेष्यसि रिक्षेषतः रिक्षेषतः रिक्षेष्यामि रिक्षेष्यावः रिक्षेष्यामः लोटि रिक्षिणोतु रिक्षिणुतात् रिक्षुणुतां रिक्षुण्वन्तु रिक्षिणु रिक्षिणुतात् रिक्षिणुतं रिक्षुणुता रिक्षणवानि रिक्षिणवाव रिक्षिणिवाम अरिक्षिणोत् लङि अरिक्षिणुताम् अरिक्षिण्वन् अरिक्षिणोः अरिक्षिणुतम् अरिक्षिणुता अरिक्षिणवम् अरिक्षिणुव अरिक्षिण्व अरिक्षिणुम अरिक्षिण्म विधिलिङि अरिक्षिणुयात् अरिक्षिणु नैव रिक्षिणुयात् रिक्षिणुयातां रिक्षिणुयोः रिक्षिणुयाः रिक्षिणुयातां रिक्षिणुयात रिक्षिणुयां रिक्षिणुयाव रिक्षिणुयाम अशलिङि रिक्षीयात् रिक्षीयास्तां रिक्षीयासुः रिक्षीयाः रिक्षीयास्तं रिक्षीयास्त रिक्षीयासं रिक्षीयास्व रिक्षीयास्म लुङि अरिक्षैषीत् अरिक्षैष्ठाम् अरिक्षैषुः अरिक्षैषिः अरिक्षैष्ठम् अरिक्षैष्ठ अरिक्षैषम् अरिक्षैष्व अरिक्षैष्म लुङि अरिक्षैष्यत् अरिक्षैष्यताम् अरिक्षैषन् अरिक्षैषः अरिक्षैषतम् अरिक्षैषत अरिक्षैष्यम् अरिक्षेष्यम् अरिक्षेष्याव अरिक्षेष्याम इति इमानि रूपाणि भवेयुः सम्यक् आम् इदानीं चिरि एतस्य एकं क्रियापदं मूले प्रदत्तवान् चिरिणोति इति चिरिणोति चिरिणुतः चिरिणुन्ति चिरिणोषि चिरिणुथः चिरिणुथः चिरिणोमि चिरिणुथः चिरिणुथा चिरिणोमि चिरिणुवः चिरिण्वः चिरिणुमः चिरिणुमः तत्र लिटि वस्तुतः गत धातु रिक्षि इति धातुः यः स्वीकृतः खलु तत्र मया कश्चन दोषः आचरितः अनेकाच् आं वक्तव्यः लिटि अनेकाच् खलु सः धातुः अतः तत्र कृभ्वस्तियोगः नाम आं प्रत्ययः भविष्यति ततः कृभ्वस्तीनाम् अनुप्रयोगः भविष्यति अतः तत्र किञ्चित् परिष्कारं कुर्वन्तु रिक्ष्याञ्चकार रिक्षयाञ्चकार रिक्षयाञ्चक्रतुः रिक्षयाञ्चक्रु इत्यादीनि रूपाणि तत्र भविष्यन्ति परन्तु वयम् अधुना चिरिधातोः रूपाणि वदिष्यामः यतः वयं तद् अधुना पठन्तः स्मः अस्तु तत्र आमिसति लिटि क्रियः अनुप्रयोगे चिरयाञ्चकार चिरयाञ्चक्रतुः चिरयाञ्चक्रुः चिरयाञ्चकर्थ चिरयाञ्चकृथुः चिरयाञ्चक्र चिरयाञ्चकार चिरयाञ्चकर चिरयाञ्चक्रुव चिरयाञ्चक्रुम भुवः अनुप्रयोग चिरयां बभूव चिरयां बभूवतुः चिरयां बभूवुः चिरयां बभूविध चिरयां बभूवथुः चिरयां बभूव चिरयां बभूव चिरयां बभूविव चिरयां बभूविम इति इमानि रूपाणि भवन्ति असः अनुप्रयोगे चिरयामास चिरयामासतुः चिरयामासुः चिरयामासिथ चिरयामासतुः चिरयामास चिरयामास चिरयामासिव चिरयामासिम आम् ततः लुट् चिरयिता चिरयितारौ चिरयितारः चिरयितासि चिरयितास्थः चिरयितास्थ चिरयितास्मि चिरयितास्वः चिरयितास्मः लृटि चिरयिष्यति चिरयिष्यतः चिरयिष्यन्ति चिरयिष्यसि चिरयिष्यतः चिरयिष्यथः चिरयिष्यामि चिरयिष्यावः चिरयिष्यामः लोटि चिरिणोतु चिरिणुतात् चिरिणुतां चिरिण्वन्तु चिरिणु चिरिणुतात् चिरिणुतं चिरिणुता चिरणवानि चिरणवाव चिरिणवाम लङि अचिरिणोत् अचिरिणुताम् अचिरिण्वन् अचिरिणोः अचिरिणुतम् अचिरिणुता अचिरिणवम् अचिरिणुव अचिरिण्व अचिरिणुम अचिरिण्म विधिलिङि चिरुणुयात् चिरुणुयातां चिरुणुयुः चिरुणुयाः चिरुणुयातं चिरुणुयातः चिरुणुयां चिरुणुयाव चिरुणुयाम आशलिङि
चिरियात् चिरियास्तां चिरियासुः चिरियाः चिरियास्तं चिरियास्त चिरियासं चिरियास्व चिरियास्म लुङि अचिरायीत् अचिरायुष्टाम् अचिरायुषुः अचिरायीः अचिरायुष्टम् अचिरायुष्ट अचिरायुषम् अचिरायुष्व अचिरायुष्म लृङि अचिरयीत् एवं भवेत् खलु अचिरयीत् अचिरयीष्टाम् अचिरयिषुः अचिरयीः अचिरीष्टम् अचिरीष्ट अचिरयिषम् अचिरीष्व अचिरीष्म लृङ् लकारे अचरयिष्यत् अचरयिष्यताम् अचरिष्यन् अचरिष्यः अचरयिष्यतम् अचरयिष्यत अचरयिष्यम् अचरयिष्याव अचरयिष्याम इति इमानि रूपाणि भवन्ति। गतधातुः अपि तत्र गुणः गुणानन्तरम् अयादेशः प्रायः मया विस्मृतः तत् परिष्कुर्वन्तु भवन्तः सुधीः श्रोतारः इति प्रार्थये। अस्तु, ततः अग्रे जिरि इति धातुः वर्तते। तत्र मूले जिरिणोति इति एकं रूपं दत्तम् अस्ति। जिरिणोति जिरिणुतः जिरिण्वन्ति जिरिणोषि जिरिणुथः जिरिणुथ जिरिणोमि जिरिणुवः जिरिण्वः जिरिणुमः जिरिण्मः लटि तदेव आं प्रत्ययः ततः कृभस्तीनामनुप्रयोगः लिटि क्षन्तव्यः। जिरयाञ्चकार जिरयाञ्चक्रतुः जिरयाञ्चक्रुः जिरयाञ्चकर्थ जिरयाञ्चक्रतुः जिरयाञ्चक्र जिरयाञ्चकार जिरयाञ्चकर जिरयाञ्चकृव जिरयाञ्चकृम भुवः अनुप्रयोगे जिरयां बभूव जिरयां बभूवतुः जिरयां बभूवुः जिरयां बभूविथ जिरयां बभूवत्थुः जिरयां बभूव जिरयां बभूव जिरयां बभूविव जिरयां बभूविम असः अनुप्रयोगे जिरयामास जिरयामासतुः जिरयामासुः जिरयामास जिरयामासिथ जिरयामासतुः जिरयामास जिरयामास जिरयामासिव जिरयामासिम लुटः लुटि जिरयिता जिरयितारौ जिरयितारः जिरयितासि जिरयितास्थः जिरयितास्था जिरयितास्मि जिरयितास्वः जिरयितास्मः लृटि जिरयिष्यति जिरयिष्यतः जिरयिष्यन्ति जिरयिष्यसि जिरयिष्यथः जिरयिष्यथ जिरयिष्यामि जिरयिष्यावः जिरयिष्यामः लोटि जिरिणोतु जिरिणुतात् जिरिणुतां जिरिण्वन्तु जिरिणु जिरिणुतात् जिरिणुतं जिरिणुत जिरणवानि जिरिणवाव जिरिणवाम जिरिणवानि जिरिणवाव जिरिणव लङि अजिरिणोत् अजिरिणुताम् अजिरिण्वन् अजिरिणोः अजिरिणुतम् अजिरिणुता अजिरिणवम् अजिरिणव अजिरिण्व अजिरिणुम अजिरिण्म विधिलिङ्गे जिरिणुयात् जिरिणुयातां जिरिणुयुः जिरिणुयाः जिरिणुयातं जिरिणुयातं जिरिणुयात जिरिणुयां जिरिणुयाव जिरिणुयाम आशलिङ्गे जिरीयात् जिरीयास्तां जिरीयासुः जिरीयाः जिरीयास्तं जिरीयास्त जिरीयासं जिरीयास्व जिरीयास्म लुङि अजिरायीत् अजिरायिष्टाम् अजिरायिषुः अजिरायीः अजिरायिष्टम् अजिरायिष्ट अजिरायिषम् अजिरायिष्व अजिरायिष्म लृङि अजरयिष्यत् अजरयिष्यताम् अजरयिष्यन् अजरयिष्यः अजरयिष्यतम् अजरयिष्यत अजरयिष्यम् अजरयिष्याव अजरयिष्याम इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते दाश। तस्य मूले रूपं दृश्यते दाश्नोति लटि दाश्नोति दाश्नुतः दाश्नुवन्ति दाश्नोषि दाश्नुथः दाश्नुथ दाश्नोमि दाश्नुवः दाश्नुमः लिटि ददाश ददाशतुः ददाशुः ददाशिथ ददाशथुः ददाश ददाश ददाशिव ददाशिम लुटि दाशिता दाशितारौ दाशितारः दाशितासि दाशितास्थः दाशितास्थ दाशितास्मि दाशितास्वः दाशितास्मः लृटि दाशिष्यति दाशिष्यतः दाशिष्यन्ति दाशिष्यसि दाशिष्यथः दाशिष्यथ दाशिष्यामि दाशिष्यावः दाशिष्यामः लोटि दाश्नोतु दाश्नुतात् दाश्नुतां दाश्नुवन्तु दाश्नुहि दाश्नुतात् दाश्नुतं दाश्नुता दाश्नवानि दाश्नवाव दाश्नवाम लङि अदाश्नोत् अदाश्नुताम् अदाश्नुत अदाश्नुवम् अदाश्नुवन्
अदाश्नोः अदाश्नुतम् अदाश्नुत अदाश्नवम् अदाश्नुव अदाश्नुम विधिलिङ्गि दाश्नुयात् दाश्नुयातां दाश्नुयुः दाश्नुयाः दाश्नुयातं दाश्नुयाता दाश्नुयां दाश्नुयाव दाश्नुयाम आशीर्लिङ्गि दास्यात् दास्यास्तां दास्यासुः दास्याः दास्यास्तं दास्यास्त दास्यासं दास्यास्व दास्यास्म लुङि अदाशीत् अदाशिष्टाम् अदाशिषुः अदाशीः अदाशिष्टम् अदाशिष्ट अदाशिषम् अदाशिष्व अदाशिष्म लृङि अदाशिष्यत् अदाशिष्यताम् अदाशिष्यन् अदाशिष्यः अदाशिष्यतम् अदाशिष्यत अदाशिष्यम् अदाशिष्याव अदाशिष्याम सम्यक् दृ इति अन्तिमः धातुः 80-द्वादशशततमः धातुः भवति दृहिंसायां मूले दृणोति इति एकं रूपं दत्तम् अस्ति वयं सर्वाणि रूपाणि कथयामः लटि दृणोति दृणुतः दृण्वन्ति दृणोषि दृणुतः दृणुतः दृणोमि दृणुवः दृण्वः दृणुमः दृण्मः दृण्मः लिटि ददार दद्रुतुः दद्रुः ददर्थ दद्रथुः दद्र ददार ददर दद्रिव दद्रिम लुटि दत्ता दत्तारौ दर्तारः दत्तासि दर्तास्थः दर्तास्थ दर्तास्मि दर्तास्वः दर्तास्मः लृटि दरिष्यति दरिष्यतः दरिष्यन्ति दरिष्यसि दरिष्यथः दरिष्यथ दरिष्यसि यतोहि रुदित् अस्ति खलु धातुः अतः तत्र वृद्ध्यस्य सनोः नैव ऋत्थनो स्ये इत्यनेन इडागमः भवेत् इति चिन्तयामि दरिष्यति दरिष्यतः दरिष्यन्ति दरिष्यसि दरिष्यतः दरिष्यतः दरिष्यामि दरिष्यावः दरिष्यामः लोटि अपि च अनिड् अस्ति वा इति भाति अस्तु तथापि लिटि लृटि तु इट् स्यादेव ऋत्थनोः स्ये इति अस्तु लोटि दृणुतात् दृणोतु क्षन्तव्यं लुटि नैव नैव सत्यं लृट् सम्पन्नः खलु लुट् लृट् सम्पन्नः अधुना लोट् सम्यक् दृणोतु दृणुतात् दृणुतां दृण्वन्तु दृणुदृणुतात् दृणुतं दृणुत दृणवानि दृणवाव दृणवाम लङि अदृणोत् अदृणुताम् अदृण्वन् अदृणोः अदृणुतम् अदृणुता अदृणवम् अदृणुव अदृण्व अदृणुम अदृण्म विधिलिङ्गि दृणुयात् दृणुयातां दृणुयुः दृणुयाः दृणुयातं दृणुयात दृणुयां दृणुयाव दृणुयाम आशीर्लिङ्गि द्रियात् द्रियास्तां द्रियासुः द्रियाः द्रियास्तं द्रियास्त द्रियासं द्रियास्व द्रियास्म लुङि अदारीत् अदारिष्टाम् अदारिषुः अदारीः अदारिष्टम् अदारिष्ट अदारिषम् अदारिष्व अदारिष्म लृङि अदरिष्यत् अदरिष्यताम् अदरिष्यन् अदरिष्यः अदरिष्यतम् अदरिष्यत अदरिष्यम् अदरिष्याव अदरिष्याम इति इमानि रूपाणि तत्र भवन्ति दृहिंसायाम् एवं खलु ततः मूले किमुच्यते वृद् व्याख्याता किं कथयति वृदिति नाम स्वादयो वृत्ताः इत्यर्थः इति तिङन्ते स्वादिप्रकरणं व्याख्याता किं कथयति इति वासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमाख्यायां श्नुविकरणं समाप्तम् नाम स्वादिप्रकरणः सम्पन्नता गतः एवञ्च अस्य स्वादिप्रकरणस्य अन्तिमः एषः पाठः चतुर्थः पाठः अपि अस्माकं क्रमे सम्पन्नः अग्रिमे पाठे अग्रिमं प्रकरणम् आदाय उपस्थिताः भवामः तुदादिप्रकरणं भवति मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्पुण्यैः महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः नमः सर्वेभ्यः श्रोतृभ्यः।